नमस्कार विद्यार्थियों। मैं महेश कुमार पारिक, सहायक आचार्य, संजय शिक्षक प्रशिक्षण महाविद्यालय, आपके समक्ष संस्कृत शिक्षण सिद्धांत को प्रस्तुत कर रहा हूँ। आशा करता हूँ आपके लिए यह अध्ययन सामग्री उपयोगी होगी। संस्कृत भाषा शिक्षण सिद्धांतों को समझने के लिए सर्वप्रथम भाषा के विषय में जानना आवश्यक है। भाषा शब्द संस्कृत की भाष धातु से भाष व्यक्तायाम वाची धातु से बना है। भाषा बना है भाष्यते अनया इति भाषा। भाषायाः आविर्भावः पंचविंशतिवर्षेभ्यः पूर्वमेव अभवत् इति भाषाशास्त्रज्ञानां मतमस्ति। उक्तं च आहारनिद्रा भयमैथुनं च समानमेतत् पशुभिः नराणां। भाषा हि तेषाम् अधिको विशेषः भाषाविहीना पशुभिः समानः। यथा जीवनाय जलं भोजनं वायुः इत्यादीनाम् आवश्यकता अनुभूयते, तथैव भाषणमपि जीवनस्य कृते अतीव आवश्यकम्। अतः एव संस्कृतभाषायां प्रसिद्धमस्ति अधोलिखितं पद्यं। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। भारतदेशे संस्कृतभाषायाः स्थानं सांस्कृतिकभाषारूपेण वर्तते। अस्याः भाषायाः शैली अन्यभाषाभ्यः विशिष्टा वर्तते। भाषेयं व्याकरणप्रधानभाषा अस्ति। संस्कृतभाषायाः शुद्धतया अवगमने, भाषणे, लेखने वा व्याकरणं ज्ञानम् अनिवार्यमस्ति। एतदर्थं संस्कृतभाषा अवगमनाय कतिपयाः सिद्धान्ताः सन्ति। येषां ज्ञानम् अध्यापकानां कृते अनिवार्यमस्ति। तेषां विश्लेषणं क्रमशः अत्र मया विधीयते। सर्वप्रथमं सिद्धान्तमस्ति भाषाशिक्षणस्य स्वाभाविकतायाः सिद्धान्तः। भाषाशिक्षणम् एका स्वाभाविकी प्रक्रिया वर्तते। भाषाम् अधिगन्तुं याः शारीरिक-मानसिक क्षमताः अपेक्षन्ते ताः विद्यार्थिनः जन्मना एव प्राप्नुवन्ति। अध्यापकैः केवलमात्रं तासाम् क्षमतानां विकासस्य यत्नः करणीयः भवति। शैशवावस्थायां शिशोः भाषावगमनम् अनुकरणेन एव भवति। यदा शिशुः गृहादितिरिक्तैः जनैः सह मिलति तदा तस्य भाषायाः मौखिकज्ञानमपि अधिकाधिकम् अभिवर्धते। एवं विधिवत् शिक्षणारम्भात् पूर्वमेव शिशुः भाषाम् अधिगन्तुं पर्याप्तरूपेण स्वाभाविकरीत्या अभिप्रेरितः भवति। द्वितीयः सिद्धान्तः वर्तते अभिरुचिसिद्धान्तः। भाषा अवगमने अभिरुचेः महत् योगदानं महत्त्वञ्च वर्तते। अतः एव विद्यालये तादृशस्य परिवेशस्य निर्माणं कर्तव्यम्। यादृशे परिवेशे छात्रः स्वयमेव स्वाभिरुचिं प्रदर्शयेत्। अधिकसमयं विद्यालये एव यापनाय च अभिलषेत्। तदा एव विद्यार्थिनः संस्कृतभाषाम् अधिगन्तुं समर्थाः भवितुम् अर्हन्ति। संस्कृतभाषां बालकानां मातृभाषा नास्ति। अस्मात् कारणात् अस्याः भाषायाः शिक्षणं विद्यालयेषु एव भवितुम् अर्हति। अतः एव रुचिपूर्णशिक्षणस्य व्यवस्था विद्यालयेषु कल्पनीया, येन छात्राः रुचिशीलाः भूत्वा संस्कृतं पठेयुः। तदर्थम् अध्यापकैः दृश्यश्रव्योपकरणानाम् उपयोगः अध्यापने करणीयः। यैः संस्कृतरोचकं, प्रेरणादायकम्, आकर्षकं च भवेत्। अत्र महत्त्वपूर्णं तथ्यमिदमस्ति यत् संस्कृतशिक्षकस्य अभिरुचिः अनिवार्यतया भवेत्। सः स्वछात्रान् पूर्णरुचिम् आधृत्य एव पाठयेत्। छात्रेषु रुच्युत्पादनाय सर्वप्रथमं पूर्वज्ञानसम्बन्धिनः प्रश्नाः प्रष्टव्याः। कठिनविषयवस्तुयुक्तपाठ्यांशानां भूमिका सारल्येन उपस्थापनीया। संस्कृतपद्यानाम् उचित यतिगतिलयानुसारेण गायेत्।
सरसशैल्याः नवाचारैश्च संस्कृतं पाठनीयम्। आवश्यकतानुसारं क्रीडया पाठः पाठनीयः, तच्च महदुपयोगी भवति। यथा प्रसंगं लघु लघु कथा श्रावणीयाः। उच्चारण सुभाषित श्लोक विमर्शादि प्रतियोगितानाम् आयोजनं कृत्वा पुरस्कार प्रदानेन च छात्रेषु रुचि उत्पन्ना भवति। तृतीयः सिद्धान्तः अभ्यास सिद्धान्तः। यथा आङ्ग्लभाषायां प्रसिद्धमस्ति, प्रैक्टिस मेक्स अ मैन परफेक्ट। अस्य सिद्धान्तस्य अपरं नाम क्रियाशीलतायाः सिद्धान्तः वर्तते। भाषाशिक्षणम् एका कला इव भवति। यथा विविधकलासु अभ्यासस्य आवश्यकता भवति, तथैव संस्कृतम् अधिगन्तुम् अभ्यासः नितराम् आवश्यकः। तरणम् अधिगन्तुम् अभ्यासस्य आवश्यकतानुभूयते, तथैव भाषाधिगन्तुम् अभ्यासः अपेक्षते। एतदर्थं निम्नकार्याणि संस्कृतशिक्षकेन स्वकीय अध्यापनकाले करणीयानि। संस्कृतध्वनीनां सम्यक् अभ्यासः कारणीयः भवति। संस्कृतश्लोकानां, काव्यानां, सुभाषितानां च कण्ठस्थीकरणस्य अभ्यासः कारणीयः। संस्कृतसूक्तीनाम् अभ्यासः कारणीयः। संस्कृत अमरकोशस्य अभ्यासः कारणीयः। संस्कृतलिङ्गानुशासनस्य अभ्यासः कारणीयः। चतुर्थः सिद्धान्तः वर्तते प्रयत्नसिद्धान्तः। भाषाशिक्षणाय कश्चन प्रयत्नः करणीयः भवति। यथा सिद्धिप्राप्तये तपस्या आचरणीया भवति, तथैव भाषाम् अधिगन्तुं प्रयत्नः अपेक्षते, येन तस्यां भाषायाम् अधिकारः प्राप्यते। महर्षि पतञ्जलिना उक्तं यत् एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुक् भवति। अर्थात कस्यापि कार्यस्य सफलतायै प्रयत्नः अपेक्षते। यथा श्रुतलेखनं, वाक्यसंरचना, अनुवादः च। पंचमः सिद्धान्तः अनुकरणसिद्धान्तः। अनुकरणं मानवस्य स्वाभाविकी प्रवृत्तिः। अनया एव बालाः कामपि भाषां सहजतया अधिगच्छन्ति। भाषाधिगमकाले बहुषु स्थलेषु अनुकरणस्यावश्यकता अनुभूयते। यथा वर्णानाम् उच्चारणं, शब्दप्रयोगः, वाक्यसंरचना इत्यादीनाम् अधिगमनम् अनुकरणेन एव अल्पे एव समये सम्भवति। प्रायः छात्राः शिक्षणभाषाशैलीमेव अनुकुर्वन्ति। अस्मात् कारणात् शिक्षकाणाम् उच्चारणं सम्यक् शुद्धं च भवितव्यम्। अस्य सिद्धान्तस्य अपरं नाम संशोधनसिद्धान्तः अपि वर्तते। शिक्षकस्य आदर्शवाचनम् आकर्ण्य एव छात्राः अनुकरणमाध्यमेन स्वत्रुटिं संशोधयन्ति। अनुवाचने छात्रविहितदोषान् शिक्षकः मित्रैरेव निवारयितुं यतते। षष्ठः सिद्धान्तः वर्तते सक्रियतासिद्धान्तः। सर्वविधकार्येषु सफलतायै तस्मिन् सतत सक्रियता अपेक्षते। भाषाशिक्षणे अपि सक्रियता नितराम् उपकारी वर्तते। निष्क्रियतावस्थायां सफलता दुष्करं भवति। भाषाधिगमने छात्राणां सक्रियता आवश्यकी वर्तते। अनया बालकानां मानसिक विकास गतिः वर्धयति। एतदर्थं शिक्षकः निम्नकार्याणि कुर्यात्। अध्यापकः स्वयमेव वक्ता न भवेत्, बालानपि उचित अवसरः दद्यात्। प्रश्नकरणार्थं छात्रान् प्रेरणा दातव्या। पाठ्येतरक्रियासु भागग्रहणाय, सक्रियता सम्पादनाय च छात्रेषु उत्सुकताम् उत्पादयितुम् अधिकाधिकः प्रयासरतः स्यात्। संस्कृतभाषायाः नवाचारैः स्वयं परिचितः भूत्वा तदर्थं छात्रान् प्रेरयेत्। सप्तमः सिद्धान्तः वर्तते क्रमसिद्धान्तः। भाषाशिक्षणसम्बद्धानां विविधोद्देश्यानां कश्चन क्रमः कल्पितः वर्तते। तदनुसृत्यैव भाषाधिगमनं स्यात्। अर्थात् भाषाशिक्षणे प्रारम्भे कस्योद्देश्यस्य पूरणीयम्, अनन्तरं कस्य इति कश्चन क्रमः अनुसरणीयः। वर्तमानसमये भाषेयं जनभाषारूपेण न वर्तते।
अस्मात् कारणात् निर्धारितोद्देशानां क्रमेण प्राप्त्यर्थं प्रयासः विधीय। अध्यापकैः अस्य सिद्धान्तस्य अपरं नाम अनुपातसिद्धान्तः वर्तते। अष्टमः सिद्धान्तः बहुमुखसिद्धान्तः। भाषाशिक्षणस्य अयं सिद्धान्तः महत्त्वपूर्णः वर्तते। संस्कृतभाषाधिगमनाय एकस्य उद्देश्यस्य प्राप्तये तत्सम्बद्ध सर्वेषां विषयाणाम् उपरि अवधानं दातव्यम्। एतदर्थं बहुप्रयासः करणीयः, तदा एव तदुद्देश्यस्य प्राप्तिः सम्भवति। यथा वाच्यपरिवर्तनम् अधिगन्तुं कर्तृकर्मवाच्ययोः परस्परं सर्वविधांशान् अवबोधनीयाः। दशमः सिद्धान्तः मौखिकसिद्धान्तः। भाषाशिक्षणे श्रोतृजीवयोः महत्त्वपूर्णभूमिका वर्तते। शिशुः जन्मनैव श्रवणभाषणयोः अभ्यसति। अस्मात् कारणात् भाषाधिगमने प्रथमं मौखिककार्यं ततः लिखितकार्यं करणीयं भवति। आरम्भे बालकाः संस्कृतशब्दैः संस्कृतभाषायाः रचनाया च परिचिताः भवेयुः। ततः लिखितकार्यारम्भः कल्पनीयः, यतोहि लिखितकार्यस्य आधारः मौखिककार्यम् एव भवति। एकादश सिद्धान्तः उद्देश्यचयन विभागसिद्धान्तः वा। साहित्यदर्पणकारेण विश्वनाथेन अस्मिन् प्रसङ्गे उक्तं प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। संस्कृतभाषाधिगमनाय तदुद्देशेषु कश्चन पूर्वापरक्रमः निश्चेतव्यः। अत्र उद्देश्यानां निर्धारणमेव महत्त्वपूर्णं कार्यम् अस्ति। तदर्थम् उपयुक्तपाठ्यसामग्री चेतव्या, अर्थात् कस्य उद्देश्यस्य प्राप्तये कीदृशी च सामग्री आवश्यकी, के च पाठ्यांशाः भवेयुः इत्यादि विषयेषु पूर्णावधानं भवितव्यम्। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। आशा से पाठः अयं भवतां कृते लाभकारी भविष्यति।